राम राम महोदय। नमस्कारः महोदय। सर्वेभ्यः अष्टाध्यायी कक्षार्थं स्वागतम्। येनाक्षरतमां नादमथितं जष्टात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौतापिदस्तां विमलैः शब्दवारिभिः समश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। वाक्यकारं वरदं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ सप्तमाध्याये द्वितीयः पादः। अमोघ अहं पाठयामि। पञ्चनिमेषं पुनरावर्तनं करोतु। अहं पाठयामि। We'll be revising the first part. So those who have memorized completely, kindly raise it. ये केपि पूर्णतः कण्ठस्थीकृतवन्तः चेत् हस्तम् अरुण कुमार महोदय। नमांसि महोदय। अथ पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः। युवोरणाकौ आयनेयीनीयः पाठः खच्चघां प्रत्ययादीनां झोन्तः अदभ्यस्तात् आत्मनेपदेष्वणतः शिङ्गोरुट् वेत्थेर्विभाषा बहुलं छन्दसि अतो बिस ऐस् बहुलं छन्दसि नेदमदसोरकोः टाङ्गसिंहसाम् इनास्याः ङेद्यः सद्वनां नस्मै ङसिंह्योऽस्मात्स्मिनौ पूर्वादिभ्यो नवभ्यो वा जसषि औङ्ग आपः नपुंसकाच जसशोषिः अष्टाभ्य औष् षड्भ्यो लुक्। हाँ नमस्ते। धन्यवादः। मुक्तलक्ष्मी। अष्टाभ्य औष षड्भ्यो लुक्। अष्टाभ्य औष षड्भ्यो लुक् स्वमोर्नपुंसकात् अतोम् अड्डतरादिभ्यः पञ्चभ्यः नेतराच्छन्दसि युष्मदस्मद्भ्यां ङसोष् ङे प्रथमयोरं शसो न भ्यसोभ्यं पञ्चम्या अत एकवचनस्य च साम आकम् आत औणलः तुह्योस्तातङ्गाशिष्यन्यतरस्यां विदेशचतुर्वसुः समासेनैपूर्वे त्वोल्यप त्वापि छन्दसि सुपां सुलुक् पूर्वसवर्णाच्छेयाडाड्यायाजालः अमोमश लोपस्त आत्मनेपदेषु। नमस्ते महोदय। लोपस्त आत्मनेपदेषु ध्वमोध्वात्
यजध्वैनमिति च तस्य तात तप्तनप्थनथनाश्च इदन्तोमसि त्वोयक इष्ट्वीनमिति च स्नात्व्यादयश्च आज्यसेरसुक अश्वक्षीरवृषलवणानामात्मप्रीतौ क्यचि आमि सर्वनाम्नः सुट त्रेस्त्रयः ह्रस्वनद्यापोनुट षट्चतुर्भ्यश्च षट्चतुर्भ्यश्च श्रीग्रामण्योश्छन्दसि गोः पादान्ते इति तोनुं धातोः शेमुचादीनां मस्जिनशोर्झलि रदिजभोरचि नेट्यलिटिरधेः धन्यवादः. I have memorized the entire padam. महोदय. I have memorized the entire padam. Yes, महोदय. So, next year, Yes, Mahodaya. continue. नेट्यलिटि रधेः रभेरशब्लिटोः लभेश्च आङो इ उपात् प्रशंसायाम् उपसर्गात् खल्गन्. Just a second. I have memorized. Yes, Mahodaya. Then close your eyes. Okay, Mahodaya. आङो इ उपात् प्रशंसायाम् उपसर्गात् खल्गन्योः न सुदुर्भ्यां केवलाभ्यां विभाषा छिन्नमूलोः उगिदजां सर्वनामस्थाने धातोः युजेर समासे नपुंसकस्य झलचः इकोचि विभक्तौ तृतीयादिषु भाषितपुंस्कं पुंवद्गालवस्य अस्थितदि सत्यक्ष्णामनमुदात्तः छन्दस्यपि दृश्यते ईचद्विवचने नाभ्यस्ताच्छतुः पानपुंसकस्य आचीनद्योर्णुं शप्स्यनोर्नित्यं सावनडुहः त्रिक्स्वस्वतवसाञ्छन्दसि दिव औत् पथिमद्रिभुक्षामात् इतोत्सर्वनामस्थाने थोन्तः फस्यटेर्लोपः. धन्यवादः. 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 श्रीविद्या last class I got you chance. Srividya. Srividya, can you tell? No, from yes. Ito Sarvanam. He said some. Start Sorry, from we didn't share you. Sarvanamastane. इतोत्सर्वनामस्थाने ठोन्तः भस्यटेर्लोपः पुंसोऽसुं गोतोणित् नळुत्तमो वा सख्युरसम्बुद्धौ अनङ्सौ ऋदुशरस्फुरदं सोनेहसाञ्च त्रिद्वत्क्रोष्टुः स्त्रियाञ्च विभाषा तृतीयादिष्वचि चतुरणडुहोरामुदात्तः संबुद्धौ ऋतैर्धातोः उपधायाश्च उदोष्ट्यपूर्वस्य बहुलं छन्दसि युवोरष्टाभ्यो लोपोरधिशप्स्यनोरुपधायास्त्रीणि इति पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः. अनुवदति स्नेहा अस्ति वा? स्नेहा नास्ति खलु? तत्र मया होस्ट भवितव्यं वा शेयर स्क्रीन कर्तुं शक्यते?
Share. साई स्मृति अस्ति वा? आमस्मि महोदय। सिद्धा अस्ति वा? आम्। अथ पाणिनीयसूत्रपाठे सप्तमाध्याये द्वितीयः पादः। अथ पाणिनीयसूत्रपाठे सप्तमाध्याये द्वितीयः पादः। अथ पाणिनीयसूत्रपाठे सप्तमाध्याये द्वितीयः पादः। सिचिवृद्धिः सिचिवृद्धिः परस्मैपदेषु परस्मैपदेषु अतो ल्रान्तस्य अतोऽल्रान्तस्य वदव्रज वदव्रज हलन्तस्य हलन्तस्य अचः अचः नेटि नेटि ह्म्यन्त म्यन्त क्षणश्वसजाग्रिणि क्षणश्वसजाग्रिणि स्वेदिताम् स्वेदिताम् ऊर्णोतेः ऊर्णोतेः विभाषा विभाषा अतो हलादेः अतो हलादेः लघोः लघोः नेड् वशीकृति नेड्वशीकृति तितुत्रथसि तितुत्रथसि सुसरकसेषु च सुसरकसेषु च दृश्यते वा? एका च उपदेशे अनुदात्तात् श्रुकः श्रुकः किति सनिग्रहगुहोश्च कृ सृ भृ वृ स्तु द्रु श्रु श्रु कृ सृ भृ वृ स्तु द्रु श्रु श्रुवल् श्रुवोलिति श्रुवोलिति श्वीदितो निष्ठायाम् श्वीदितो निष्ठायाम् यस्य विभाषा आदितश्च विभाषा
विभाषा भावादिकर्मणोः भावादिकर्मणोः क्षुब्धस्वान्त क्षुब्धस्वान्त ध्वान्तलग्न ध्वान्तलग्न म्लिष्टविरुद्ध म्लिष्टविरुद्ध फाण्टबाढानि फाण्टबाढानि मन्थमनस्तमः मन्थमनस्तमः सक्ताविस्पष्ट सक्ताविस्पष्ट स्वर स्वरा अनायासभृशेषु अनायासभृशेषु धृषिशशी धृषिषसि वैयात्ये वैयात्ये दृढस्थूलबलयोः दृढस्थूलबलयोः प्रभौ परिवृढः प्रभौ परिवृढः ये सर्वे those who can switch on the cameras, please switch on the cameras so I can understand who are all telling and what is it, because that is why we have opted for meeting. So if it is possible, please switch on the cameras so we can understand. Prabhau parivridaha प्रभौ परिवृढः कृच्छ्रगहनयोः कषः कृच्छ्रगहनयोः कषः घुषिः अविशब्दने अर्धेः सन्निविभ्यः अभेश्चाविदूर्ये नेरध्ययने वृत्तं वादान्तशान्त पूर्णदस्त स्पष्टच्छन्न ज्ञप्ताः ऋष्यमध्वर सङ्घुषास्वनाम् हृषेर्लोमसु हृषेर्लोमसु पुनः वदतु
साई स्मृति न श्रूयते। हरि ओम। ऑडियो कनेक्टिविटी स्नेहा राम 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 महोदय। अस्तु, कस्मिन् सूत्रे वयं स्मः? ऋषेर्लोमसु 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 अपचितश्च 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 हृह्वरेः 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 छन्दसि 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 अपरिहृताश्च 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 सोमेह्वरितः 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 ग्रसितस्खलितस्तबित ग्रसितस्कभितस्तभितः ग्रसितस्कभितस्तभितः तत्र विसर्गः मास्तु। ग्रसितस्खलितस्तभित ग्रसितस्कभितस्तभित ग्रसितस्कभितस्तभित उत्तभितचत्त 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 विकस्ताविशस्त्र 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 शंस्त्रशास्त्र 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 तरुत्र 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 वरुत्र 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 वरुत्रीः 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 उज्ज्वलिति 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 क्षरिति क्षमिति क्षरिति क्षमिति क्षरिति क्षमिति वमिति अमिति वमिति अमिति वमिति अमिति इति च इति च आर्धधातुकस्य आर्धधातुकस्य इड्वलादेः इड्वलादेः स्नुक्रमोः स्नुक्रमोः अनात्मनेपदनिमित्ते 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 ग्रहोलिटि दीर्घः ग्रहोलिटि दीर्घः वृतो वा वृतो वा नलिङि नलिङि तिचि च परस्मैपदेषु सिचि च परस्मैपदेषु इट् सनिवा इट्सनिवा लिङ्सिचोः लिङ्सिचोः आत्मनेपदेषु आत्मनेपदेषु ऋतश्च संयोगादेः स्वरति सूति सूयति धूयोदितो वा
थूयोदितो वा थून्योदितो वा रथादिभ्यश्च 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 निरः कुशः निरः कुशः निरः कुशः इन्निष्ठायाम् इन्निष्ठायां तीशसहलुभ तीषसहलुभ रुषरिषः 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 सनीवन्तर्ध सनीवन्तर्ध भ्रश्चदम्भु भ्रश्चदम्भु श्रीसृयु शिश्रुयु ऊर्णु ऊर्णु भरज्ञपि सनाम् भरज्ञपि सनाम् क्लिशः क्लिशः क्त्वानिष्ठयोः क्त्वानिष्ठयोः पूङश्च वसति क्षुधोरिट् वसति क्षुधोरिट् अञ्चेः पूजायाम् लुभो विमोहने द्रवश्च्योक्त्वि उदितो वा सेसिचि कृतचृत छृदत्रिदनृतः क्षुदत्रिदनृतः एकनिमिषम् एकनिमिषम् इदानीं दृश्यते वा? आं महोदय सेसिचि कृतचृत छृदत्रिदनृतः क्षुदत्रिदनृतः गमेरिट् परस्मैपदेषु परस्मैपदेषु न वृद्ध्यश्चतुर्भ्यः तासि च क्लुपः अचस्तास्वत् थल्यनिटो नित्यम् उपदेशे त्वतः ऋतो भारद्वाजस्य बभूत आततन्थ जगृम्भ ववर्धेति निगमे विभाषा सृजिदृशोः इडत्यर्ति इडत्यर्ति व्ययतीनां
व्ययतीनां व्ययतीनां वस्वेकजात् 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 घसां खसां खसां विभाषा गमहन विदविषां विभाषागमहनविदविषां विभाषागमहनविदविषां सन्निसन् विभाषा गमहन विदविषां ओ वाक्य सन्निसं सन्निं सन् तत् किम् अस्ति तत् वस्तुतः अत्र सन्निससनिवांसं तत्र एकनिमिषम् एकनिमिषम् संशयः अस्ति अहमागच्छामि इदानीं दृश्यते वा स्नेहा भगिनी आं दृश्यते महोदय सनिं ससनिवांसं सनिं सस सनिं सस निवांसं निवांसं ऋद्धनोः ऋद्धनोः स्ये स्ये अन् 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 अञ्चे सिचि अञ्जेः वा अञ्चेः वा तत् जेः इति तत्र इति अस्ति वा अञ्जे अमोघ अञ्जेः वा अञ्चेः वा अंजेः अञ्जेः वा आम् मम पुस्तके अञ्चेः इति अस्ति अस्तु अञ्जे सिचि अंजे सिचि स्तु सु धूइभ्यः स्तुसुधून्भ्यः परस्मैपदेषु परस्मैपदेषु यम रम नमातां सक्च यमरमनमातां सक्च यमरमनमातां सक्च अत्रापि रञ्चत् वशामति अस्ति रञ्ज्वशां खलु तत्र मोघ आमां रञ्जुवश इति अत्रापि मम पुस्तके रञ्चुवशा चकारः अस्ति प्रायः पुस्तके सर्वत्र एवमेव अस्ति एतद् अपरं पुस्तकं स्मिपूङ् रञ्ज्वशां सनि स्मिपूङ् रञ्ज्वशां सनि रञ्ज्वशां सनि स्मिपूङ् रञ्ज्वशां सनि रञ्ज्वसां शनि किरश्च पञ्चभ्यः किरश्च पञ्चभ्यः रुदादिभ्यः सार्वधातुके रुदादिभ्यः सार्वधातुके पृथक् पृथक् कृत्वा वदामः प्रथमकक्षा खलु रुदादिभ्यः सार्वधातुके ईशस्ये ईडजनोर्ध्वे च लिङ्गः सलोपः लिङ्गः सलोपः अनन्त्यस्य
अनन्त्यस्य अतो येयः अतो येयः आतो गितः आतोङितः आनेमुक् आनेमुक् ईदासः ईदासः अष्टन आविभक्तौ अष्टन आविभक्तौ रायोहलि रायोहलि युष्मदस्मदोः युष्मदस्मदोः अनादेशे अनादेशे द्वितीयायाञ्च द्वितीयायाञ्च प्रथमायाश्च प्रथमायाश्च द्विवचने भाषायां द्विवचने भाषायां योचि योचि शेषे लोपः शेषे लोपः मपर्यन्तस्य मपर्यन्तस्य युवावौ द्विवचने युवावौ द्विवचने यूयवयौ जसि यूयवयौ जसि त्वाहौसौ त्वाहौसौ तुभ्यमह्यौ ङञि तुभ्यमह्यौ ङञि त्वममौ गसि तव तव मम पुस्तके त्वं तव ममौ ङसि क्षम्यतां तव ममौ ङसि तव ममौ ङसि त्वामेव त्वमौ एकवचने त्वमौ एकवचने प्रत्ययोत्तर पदयोश्च पदयोश्च वस्तुतः प्रत्यय उत्तरपदयोश्च उत्तरपदयोश्च त्रिचतुरोः त्रिचतुरोः स्त्रियां तिसृ च तस्र अचिरऋतः अचिरऋतः जराया जरस्यन्यतरस्यां त्यदादीनामः त्यदादीनामः किमः कः किमः कः कुतिहोः कुतिहोः क्वाति क्वाति तदोः ससावनन्त्ययोः ससावनन्त्ययोः तदोः ससावनन्त्ययोः अदसः
औसुलोपश्च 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 इदमोमः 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 दश्च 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 यस्सौ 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 इदोयि पुंसि इदोयि पुंसि इदोयि पुंसि अनाप्यकः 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 हलिलोपः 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 ऋजेर्वृद्धिः मृजेर्वृद्धिः मृजेर्वृद्धिः अचो अचो निनिति अचोज्ञिणिति अचोज्ञिणिति अत उपधायाः अत उपधायाः अत उपधायाः तद्धितेष्वचाम् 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 आदेः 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 किति च किति च सिचिप्रभौ इत्सनि सिचिप्रभौ इत्सनि सिचिप्रभौ इत्सनि अचस्तास्वत् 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 आतो जराया अष्टादश आतो जराया अष्टादश आतो जराया अष्टादश इति पाणिनीयसूत्रपाठे इति पाणिनीयसूत्रपाठे इति पाणिनीयसूत्रपाठे सप्तमाध्याये द्वितीयः पादः सप्तमाध्याये द्वितीयः पादः सप्तमाध्याये द्वितीयः पादः उत्तमम्. So today is the first class of 7th adhyaya, second pada. I'm glad that everybody is here. So next class we will do the full padas, and wherever small sutras are there, we'll do full sutras. In the third class, we will try to tell the full sutra. The fourth class, all the big sutras also we'll try to. Meanwhile, we'll start practicing the sutras of first pada and also second pada. Second pada, 20 sutras per day. You please start. Only first few sutras are slightly bigger. The last sutras are very, very small. Easily we can by heart, provided we have techniques and we use the fingers and we try to use all the techniques that have been told earlier. So now, Amogha, I request you to continue the abhyasa of first pada. Later, we can see. If anybody has by-hearted full adhyaya, let them be given chance. But also give chance to those people who want to read. Because there may be people who have done and repeatedly they are only telling. So let us give chance to others also who want to tell. Everybody should participate in recitation, chanting, at least seeing the book and chanting. I will lower everyone's hand. Is there still anyone who has not chanted even once, who would like to chant there? Aparajita. See, some people who have not had time to by heart the sutras, or if they feel that they are going to be fluent learners, it's okay. We should encourage them also. Let them also tell. As Goda told in the class. Sure. Okay. Vijay Singh Mahodaya, has he told? I have not heard him. That's why. विजय सिंह महोदय. जी जी, नमो नमः. हाँ, आपने कभी ना आपको ना कभी पढ़ने का मौका मिला है सिंह जी? नहीं जी, नहीं. आप अभी पढ़ना चाहते हैं? आम आम अवश्य. द्वितीय पाद.
प्रथमपादे प्रथमपादः युवर्नाकः आयनेयनीयः फड् खच घाम् प्रत्ययादीनाम् आयनेयीनीय आयनेयनीयः फड् खच घाम् प्रत्ययादीनाम् प्रत्ययाद जी प्रत्ययादीनाम् जो अन्तः अदभ्यस्तात् आत्मनेपदेष्वनतः शीङ्गो रुट् बेतेर्विभाषः बहुलं विभाषा छन्दसि विभेद विसर्गनम् विसर्जन बेतेर्विभाषा बहुलं छन्दसि अतोभिस् एस् बहुलं छन्दसि नेदमसोरकोः नेदमद नेदमदसोरको नेदमदसोरकोः टागसि गसामिनात्स्याः ङेर्यः सर्वनाम्नः स्मै गसीकयोः स्मास्मिनौ पूर्वादिभयो नभभयो वा नवभ्यो वा नभभयो वा नवभ्यो नवभ्यो पूर्वादिभयो नवभ्यो वा जसाशि ओङ् आपः नपुंसकाच ओङ् धन्यवादः महोदय, धन्यवादः, नमो नमः नमो नमः। प्रेमराज महोदयः सः पठितवान् वा? प्रेमराज महोदय महोदय भवान् पठितवान् वा? प्रेमराज जशासोषि अष्टाभ्य ओषे औष अष्टाभ्यवोषे औष औष औषे अष्टाभ्य औषे षड्भ्यो लुक् त्वमो नमुंसकाते अथोम् अदिग्ददरादिभ्यः पञ्चभ्यः नेतरा छन्दसि युष्मदस्मद्भ्यां नसोष ङेः प्रथमयोरं शसोन व्यसोभ्यं धन्यवादः महोदय, धन्यवादः। धन्यवादः। गोदा भगिनी पञ्चम्यात् अङ्गेन सोल् गोदा अस्ति वा? अन्म्यूट् करोतु। राम राम महोदय। राम राम। पञ्चम्यात् एकवचनस्य च साम आकम् आत औनलः तुह्योस्तातङ्गाशिष्यन्यतरस्यां विदेश्चतुर्वसुः समासेनैः पूर्वेक्त्वो ल्यप् त्वापिच्छन्दसि सुपां सुलुक् पूर्वसवर्णाच्छेयाडाड्याया जालः अमोमश् लोपस्त आत्मनेपदेषु ध्वमोद्ध्वात् यजध्वैनमिति च तस्य तात तप्तनप्तनथनाश्च इदन्तोमसि त्वोयक् इष्ट्वीनमिति च स्नाद्यादयश्च आज्यसेरसुक् अश्वक्षीरवृषलवणानामात्मप्रीतौ क्यचि आमि सर्वनाम्नः सुट् त्रेस्त्रयः ह्रस्वनद्यापोनुट् षट्चतुर्भ्यश्च श्रीग्रामण्योश्छन्दसि गोः पादान्ते इति तोनुं धातोः शेमुचादीनां मस्जिनशोर्झलि रधिजभोरचि नेट्यलिटिरधेः। धन्यवादः। भवती कण्ठस्थीकरणं कृतवती वा गोदा भगिनी? किञ्चित् कुर्वन् अस्मि महोदय। करोतु। नेक्स्ट
translation. Rajyalakshmi Bhagini, K. Rajyalakshmi. Mahodaya, Sampurnam unmuted, Mahodaya. Am I? Yes. Not Sampurnam is unmuted. K. Rajyalakshmi. Namaste. No. No, Mahodaya. K. Rajyalakshmi. Patatu. படிக்க முடியுமா? राज्यलक्ष्मी भगिनी. नमस्ते महोदय. पठितुं शक्यते वा? न शक्यते महोदय. अस्तु अस्तु, चिन्ता नास्ति, चिन्ता नास्ति. अस्तु, अग्रे गच्छामः. श्रीलक्ष्मी ये. नमस्ते महोदय. पठितुं शक्यते वा? पठितुम्. अभ्यासं कृतवती वा? एकनिमिषम् अहं वदामि, अभ्यासं कृत्वा पठन्तु इति. किमर्थम् इत्युक्ते, यदि भवन्तः एकसूत्रमध्ये दोषं कुर्वन्ति चेत् किमपि नास्ति, परन्तु यदि दोषाः बहु सन्ति चेत् अन्येषां क्लेशः भवितुम् अर्हति. किञ्चित् अभ्यासं कृत्वा अवश्यं वदन्तु इति प्रार्थये. सरिता गर्ग I think can tell. सरिता गर्ग भगिनी I think. महोदय. रधिजभो रचि नेट्यलिटि रधेः रभे रशबलिटोः लभेश्च आङ्गोयि उपात्त शंसायाम् उपसर्गात् खल्घयोः नसुदुर्भ्यां केवलाभ्यां विभाषा चिन्नमूलोः उगिदचां सर्वनामस्थाने धातोः युजेरसमासे रपुस्तकस्य झलचः इकोचि विभक्तौ तृतीयादिषु भासित पुंसकं वद्गालव्यस्य गालवस्य अस्ति दधि सख्यक्षरा मनङ्गुदात्तः छन्दस्यपि दृश्यते इच द्विवचने नाभ्यस्ताच्छतुः वा नपुंसकस्य आच्छिन्नद्योर्नुम. धन्यवादाः. नमस्कार. जी रामचंद्रन महोदय. रामचंद्रन जी. नमस्ते नमस्ते महोदय. शस्यनोर नित्यं सावन. अरे शप्शनोर नित्यं. शप्शनोर नित्यं. शप्शनोर नित्यं सावनुद्दुहः दृगस्वा वता तवसां छन्दसि दिव औत् पतिमत् युर्भुक्षमात् इतोत् सर्वनामस्थाने तोन्तः बस्यते लोपः पुंसो शुंग गोतो नित. धन्यवादाः महोदय. धन्यवादः. देवव्रत पार्थसारथी. आं महोदय, कण्ठस्थीकृतं महोदय. ओ भवती पूर्वम् उक्तवती खलु? आं महोदय. अस्तु. अपराजिता सापि उक्तवती वा पूर्वम्? वदतु. गोतोर्णित् नलुत्तमो वा सख्युरसम्बुद्धौ अनंसौ ऋदुषणस्पुरुदं सोनेहंसां च त्रिज्वत्क्रोष्टुः स्त्रियां च विभाषा तृतीयादिष्वचि चतुरनडुहोरामुदात्तः संबुद्धौ ऋत इधातोः
ऋत इधातोः इद्धातो ऋत इधातोः उपधायाश्च उदोष्ठ्यपूर्वस्य बहुलं छन्दसि युवोरष्टाभ्यो लोपोरधिशप्ष्यणोरुपधायास्त्रीणि इति पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः। पराजिता भवत्याः गृहं कुत्र अस्ति? भवती कुत्र वसति? दुबै नगरे वसामि। मुम्बै वा? दुबै मुम्बै न दुबै। दुबै UAE। अस्तु अस्तु, दुबै नगरे वसति। आम् तत्र संस्कृतं पठति वा? आम् संस्कृतं पठामि। उत्तमम् उत्तमम्। कस्यां कक्षायां पठसि भवती? अहं षष्ठ्यां कक्षायां पठामि। अस्तु उत्तमम्। एतस्य पठनार्थं तु पुस्तकं किमपि अस्ति वा? सङ्गणक अष्टाध्यायी पुस्तकमेव अस्ति। चौकाम्बा पब्लिकेशन् अस्ति। तद् दुबै नगरे लभ्यते वा इति न जानामि, परन्तु भारते तु लभ्यते। भारते अवश्यं लभ्यते। तत् क्रेष्यामि एव, किन्तु लभ्यते एव वा? अवश्यं लभ्यते, अवश्यं लभ्यते। अस्तु, धन्यवादः। धन्यवादः। अस्तु, अमोघ समापयामः वा? आम्। अस्तु, किञ्चित् शान्तिमन्त्रम् उक्त्वा समापयतु। प्रथमं येनाक्षरमेव शान्ति देव आरम्भेऽपि पाणिनीस्मरणम् अन्तेऽपि पाणिनीस्मरणम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। लोकाः समस्ताः सुखिनो भवन्तु। राम राम। सर्वे अभ्यासं कृत्वा आगच्छन्तु। मंगलवासरे पुनः द्वितीयपादस्य अभ्यासं कुर्मः। If you can, please tell your friends also to join the course. Already second pada is done. More your friends and others also can join the course if they are interested. Only those who are interested. Sushila Bhagini, Bhavatim Drishta Aham Ananditoham. Sushila Bhagini, all of you just please salute our Sushila Bhagini. Sushila Bhagini is a veteran. She is a Bhagavata Dharma follower, and she has attended the Ashtadhyayi class of my previous batch fully. As I have been telling, she has gone very thin. She has gone very அடிக்கடி அந்த உப்பு குறைஞ்சு போகுது, மருந்து சாப்பிட்டதுனால சாப்பாடு இன்டேக் இல்ல. She is our permanent inspirer and motivation person. So she is in Delhi and she supports Vyoma from all directions. She attends classes and she tells others also. She has trained people who have become teachers now. Ratnashri Bhagini is one such student trained by her. Ratnashri Bhagini also, sometimes she comes to our class. Today I don't know that she is there, but normally she comes. She is also learning Vyakarana and Bhagavatam and all these things. So they are all senior students of our class. Very happy to see you. That is why this meeting, adinalda in the meeting pota ellarum mukathiyadu paakalam. So please, if you see, the best way to motivate me is to switch on your video. I will be very happy if I see you, all of you. That's all I need. There's nothing else I need for my day to be the best day. If I see you all, I am very happy. Especially students and other elders, etc. If I see you all, that gives me energy and that gives me motivation to continue this. So whenever possible, please do switch on your videos and participate in the class. It will help us all. Namaste Mahodaya. Namaste. So as and when I remember all our people, I will introduce everybody.
and we will see how we can be a very close group who can learn Ashtadhyayi and teach Ashtadhyayi to the whole world. Dhanyavada. ಧನ್ಯವಾದ. We should become that force who learn Ashtadhyayi and teach Ashtadhyayi to the whole world. Dhanyavada. ಧನ್ಯವಾದ ನಮಸ್ಕಾರ ಧನ್ಯವಾದಗಳು ಮಹೋದಯ. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ ಮಹೋದಯ.